राता घरात वरणा पद्मा नेत्र सुनास्या वदन कंता तोपी समाला दण्ड तमण्डो धरा घट्यांकराक्षक त्रैगुण्य रहिता त्रैलोक्य पालक विश्वयक भक्तवसल कलियुगे श्रीस्वामी समरतावतारधार सपा मा ब्रह्माणन्द परमसुखदेवनं ज्ञा द्वन्द्वाधितं गगनसदृश सत्त्वमस्यादिलक्षम् एकां नित्यं विमलमचलम् सर्वते साक्षि भूतम् बावाधितं त्रिगुणरहितं सद्गुरु गुरुर देवो महेश्वरा गुरुशास्वर ब्रह्म तस्मै श्रीगुरवे नमः हरि ओमी सद्गुरु स्वामी समर्थमारा देवता व्यो नमः आवनाति तुलसीपत्र समर्पय सद्गुरु स्वामी समर्तमारा देवताम्यो नमः आसना ते तुलसीभद्रं समर्पयामि ओ

पूर्ण ब्रह्माय विद्महे परमांसाय धीमहि तनां स्वामी प्रचोदयात् श्रीसद्गुरु स्वामी समर्च देवताभ्यो नमः मन्त्रपुष्पाञ्जलि समरपयामि सद्गुरु स्वामी समर्थ महाराजदेवताभ्यो प्रार्थना प्रार्थनापूर्वाक् नमस्कारं करोमि हरि ओं तत्स हरिः ओं तत्स हरि तत्स